गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। देवावूचुः ॐ देवि प्रपन्नार्तिहरे प्रसीद, ॐ प्रसीद मातृजगतोऽखिलस्य, ॐ प्रसीद विश्वेश्वरि पाहि विश्वम्, ॐ त्वमीश्वरी देवि चराचरस्य, ॐ आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घ्यवीर्ये। ॐ त्वं वैष्णवी शिद्रनन्तवीर्या, ॐ विश्वस्य बीजम्, ॐ परमासि माया सम्मोहितं देवि समस्तमेतत्, ॐ त्वं वै प्रसन्ना भुविमुक्तिहेतुः, ॐ विद्या समस्तास्ता देवी भेदाः, ॐ स्त्रियः समस्ताः सकला जगत्सु, ॐ त्वयैकया पूरितमम्बयैतत्, ॐ काते स्तुतिस्तव्यपरापरोक्तिः, ॐ सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुतयेका वा भवन्तु परमोक्तयः, ॐ सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थितिः स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते। ॐ कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। ॐ सृष्टिस्थितिविनाशानां हेतुभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते। ॐ शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। ॐ हंसयुक्तविमानस्थे ब्रह्माणी रूपधारिणी कौशाम्भक्षरिके देवी नारायणि नमोऽस्तुते। ॐ त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। ॐ मयूरकुक्कुटव्रते महाशक्तिधरे नघे कौमारीरूपसंस्थाने नारायणि नमोऽस्तुते। ॐ शङ्खचक्रगदाशार्ङ्गगृहीतब्रह्मायुधे प्रसीद वैष्णवीरूपे नारायणि नमोऽस्तुते। ॐ गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वाराहरूपिणि शिवे नारायणि नमोऽस्तुते। ॐ नृसिंहरूपेणोग्रेण हन्तं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। ॐ किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चेन्द्री नारायणि नमोऽस्तुते। ॐ शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते। ॐ दंष्ट्राकराळवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। ॐ काळरात्रिस्वरूपेण त्रैलोक्यमथनोद्यते महाशक्ते नारायणि नमोऽस्तुते। ॐ महालक्ष्मी शिवे शान्ते सर्वसिद्धे पराजिते मोहरात्रिमहावीर्ये नारायणि नमोऽस्तुते। ॐ लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टे स्वधे ध्रुवे महारात्रि महामाये नारायणि नमोऽस्तुते। ॐ मेधे सरस्वतिवरे भूतिबाभ्रविज्वालिनी नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते। ॐ सर्वतः पाणिपादान्ते सर्वतोक्षिशिरोमुखे सर्वतः श्रवणघ्राणे नारायणि नमोऽस्तुते। ॐ सर्वेन्द्रियगुणाभासे सर्वेन्द्रियविवर्जिते सर्वेन्द्रियार्थतत्त्वज्ञे नारायणि नमोऽस्तुते। ॐ सर्वदेवाधिदेवस्य सर्वस्यां सर्वप्राणहरे शक्ते नारायणि नमोऽस्तुते। ॐ सर्वभूतशरीराणां विनाशोत्पत्तिकारणे सर्वावस्थागते देवी नारायणि नमोऽस्तुते। ॐ सर्वेषामेव भूतानां भुक्तिमुक्तिप्रदायिनी सर्वदुःखहरे देवी नारायणि नमोऽस्तुते। ॐ शक्त्याकल्पितसर्वाङ्गे सर्वाविद्याविनाशिनी सर्वविद्याधिपे देवी नारायणि नमोऽस्तुते। ॐ सर्वरोगप्रशमनी सर्वोपद्रवनाशिनी सर्वकामप्रदे देवी नारायणि नमोऽस्तुते। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते। ॐ एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते। ॐ ज्वालाकराळमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाळि नमोऽस्तुते। ॐ हिनस्ति दैत्यते जांसि स्वनेन पूर्यया जगतु सा घण्टा पातु नो देवी पापेभ्यो नस्तुतानि वः। ॐ असुरासृग्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु। ॐ चण्डिके त्वां वयम्। ॐ रोगानशेषानपहं सुतुष्टा हृष्टा तु कामान् सकलानभीष्टान्। ॐ त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताश्याश्रयतां प्रयान्ति। ॐ एतत्कृतं यत्कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या। ॐ विद्यासु शास्त्रेषु विवेकदीपेषु आद्येषु वाक्येषु च कात्वदन्या ममत्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम्। ॐ रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम्। ॐ विश्वेश्वरी त्वं परिपासि विश्वम्। ॐ विश्वात्मिका धारयसीति विश्वम्। ॐ विश्वेशवन्द्या भवति। ॐ भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः। ॐ देवि प्रसीद परिपालयनो रिभीतेः नित्यं यथा सुरवधातधनैव सद्यः पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान्। ॐ प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्य लोकानां वरदा भव।